प्रदोषस्तोत्रं श्रीगणेशाय नमः जयदेवजगन्नाथ जयशङ्करशाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्बराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शंभो जयचंद्रार्धशेखर जय, जय कोट्यक संकाश जयानंद गुणाश्रय जय भद्र जय विपाक्ष जयाचित्य निरंजन जयनाथ कृपा सिंधो जय, जय भंजन, जय दुस्तर संसार सागरोत्तारण प्रभो प्रसीद मे महादेव संसारात सर्वपापक्षयं कृत्वा रक्षमां परमेश्वरः महादारिद्र्यमग्नस्य महा च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीदं मम शङ्कर दरिद्रः प्रार्थयेद्येवम् प्रदोषे गिरिजापतिम् अर्ताड्यो वातराजा वा प्रार्थयेद्येवमीश्वरं दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात्तव शङ्करः शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दश्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमरिसन्तापाः शमं यान्तु महीतले सर्वशस्य समृद्धिश्च भूयात्सुखमयादिशः एवमाराधयेद्येवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत्पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रद इति प्रदोषस्तोत्रं सम्पूर्णम्